स्तुतिशतकम् पाण्डित्यम् परमेश्वरी स्तु नैवाश्रयन्ते गिरा वैरिञ्चान्यपि गुम्पनानि विगलत् गर्वाणि शर्वाणि ते स्तोतुम् त्वाम् परिपुल्लनीलनः स्यामाक्षि कामाक्षि माम् वाचालीकुरुते तथापि तभगद्विषे तनुभृथाम् दारिद्र्यमुद्राद्विषे संसाराक्यतमो मुषे पुररिपो वामाङ्कसीमाजुषे कम्पातीरमुपेयुष कुटीम् जग्मुषे विस्वत्राणपुषे नमोस्क सततम् तस्मै ज्योतिषे ये सन्ध्यारुणयन्ति शङ्करझटा कान्तारसन्तार्भकम् सिन्धूरन्तिशये पुरन्तरवधू सीमन्तसीमान्तरे पुण्यम् ये परिपक्वयन्ति भजता काञ्चीपुरम् माममी पायासु परमेश्वरप्रणयिने पादोद्भव पांसवाः कामाढम्भरपूरया सशिरुच कम्रस्मितानम् द्विष कामारे अनुरागसिन्धुमधिकम् कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदाद्री कारुण्याकुलमानसा भगवते कम्पातटे जृम्भते कामाक्षीणपराक्रमप्रकटनम् दृशा स्यामाक्षी रसहोतरस्मितरुचे प्रक्षालिता वामाक्षी जनमौलिभूषणमणि वाचां परा देवता कामाक्षी विभाति कापि करुणा कम्पतटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मना मानने सीमाशून्यकवित्पवर्षजननी या कापि काधम्बिनी काचित्तमकन्धली कामाक्षा करुणा कटाक्षलहरे, कामाय मे कल्पताम् कुमुदिनी पुण्याङ्कुरम् दर्शयन् ज्योत्स्ना सङ्गमनेऽपि कोकमिथुनम् मिश्रम् समुद्भावयन् कालिन्ती लहरी दशाम् प्रकटयन् कम्राम् नभस्यद्बुधाम् कस्मिन् नेत्रहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलसुषमै तारुण्यलीलागृहैः तारानादकिशोरलाञ्छितकषे ताम्रारविन्ते क्षणैः मात मनो मनसि

कम्पातीरशरे घनस्तनभरै पुण्याङ्कुरैशाङ्करैः नित्यम् निच्चलतामुपेत्यमरुताम् रक्षाविधिं पुष्णती तेजः सञ्चय पाटवेन किरणान् उष्णद्युतेर्मूष्णति काञ्चीदेश कदा विदीप्ति विश्वान्तरे जृम्भते काचिच्चित् स्मृतापि तमसाम् निर्वापिकदीपिक कान्तैकेशरुचांशयै भ्रमरितं मन्दस्मितैः पुष्पितं कान्त्या पल्लवितम् तथैव पधयो नेत्रद्विषा पत्रितम् विदधति कल्याणजन्मस्थली काञ्चीमत्यमः मणिर्विजयते काचित् कृपा कन्दली राकाचन्द्र समानकान्ति नाकातिराजस्तुता मोकानामपि कुर्वती सुरधुनि नीकाश वाग्वैभवम् श्रीकाञ्चीनकरीविकाररसिका शोका बहत्री सता एका पुण्यपरम्परा पशुपते आकारिणी राजते जाता शीतलशैलतस्सुकृतिनाम् दृश्या लोकानाम् क्षणमात्रसंस्मरणथ सन्ताप आश्चर्यम् भगुकेलनम् वितनुते नैश्चल्यम् आभिव्रती कम्पाया तटसेम्नि कापि तटिनी कारुण्यभाधोमयी ऐक्यम् येन विरश्यते हरतनौ दम्भावपुम्भाविके रेखा यत् कशशीं निशेखर दशां नैषाकरी गाहते औन्नत्यं परमेति येन स महान् मेना सानुमान् कम्पातीरविहारिणा सचरणा तेनैव वयम् अक... क्ष्णोश्च स्तनयो श्रियश्रवणयो बाह्वो च मूलम् स्पृशन् उत्तंशेन मुखेन च प्रतिदिनं द्रोह्यन् पयो जन्मने माधुर्येण गिराम् गतेन मृधुना हंसाङ्गनां क्षेपयन् काञ्चीशीम् निशकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः कण्ठम् शान्द्रमसम्बतम् समनिसं काञ्चीपुरे केलनं काला यच्च वितस्करीम् तनुरचिम् कर्णे जपे लोचने तारुण्योष्मनकम् जङ्गास्पृशम् कुन्तलम् भाग्यम् देशिकसञ्चितम् मम कथा सम्पादयेदम्बिगे तन्वानम् निजकेलिसौधशरणे नैसर्गीणाम् गिरां के केदारम् कविमल्लसूक्तिलहरे सश्च श्रियां शाश्वतम् अंहो वञ्चन चुञ्चु न भजे काञ्चीपुरीमण्डनम् पर्यायच्छ विपाकशासनमणे पुष्पेशवम् पौरुषम् आलोके मुकपङ्कजे सदधी सौधाकरीं चातुरीं शोटालङ्क्रियमाणपङ्कजवने वैरागमप्रक्रिया मुग्धस्मेरमुखी गणस्तनतटी मूर्जालमद्याञ्चिता काञ्ची सीमनि कामिनी विजयते काचित् यस्मिन्नम्ब भवत्कटाक्षरजनी मन्तेऽपि मन्तस्मित ज्योत्स्ना संस्नपिता भवत्यभिमुखी तम् प्रत्यहो देहिनम् प्राक्षामाशिकमाधुरी मदपर व्रीडाकरी वैकरी कामाक्षी स्वयमातनोत्यभिश्रुतिम् वामे क्षणे वक्षणम् कालिंदी जलकास्मितचि स्वर्वाखिनी पादसी प्रौढत्वान्तरुषस्फुटाधरमहो लौहित्यसन्ध्योतये माणिक्योपलकुन्तलांशुशिकिनी व्यामिश्रदूमश्रुयः कल्याणैकभुवकटाक्षसुमषा का कामाक्षि राजन्ति ते कलकलरणत् काञ्ची काञ्ची विभूक्षणमालिका कषबलशश्च चंद्र चंद्रवत स सधर्मिणी कविकुलिश्राव श्राव मिल पुलकाङ्कुरा विरचितशिरकम्पा कम्पा, कम्पा तटे जगदम्बिका सरसवचसाम्वीषि नीशि भवन्मधुमाधुरी भरितभुवना कीर्तिर् मूर्त्तिर्मनो भवजित्वरी जननि मनसो योग्यम् तव जायते कदमिव विना काञ्चीभूषे कडाक्षतरङ्गितम् भ्रमऋतसरित्कूलो नीलोत्पलप्रभया आभया नत जनतमकण्डी तुण्ठीरसीम्नि विजृम्भते पाखप्रसूनचरासन प्रतिभटमनोहारी नारी मणि मधुरवचसो मन्दस्मेरो मदङ्गजकामिनः तरुणीमजूषतापिञ्चाप तमपरिपन्दिनः कुचबरनधा कुर्युर्भद्रम् कुरङ्कविलोचनः कलित का करुणा कांची भज कपाली का महोत्सवा कमल सुषमा कक्षारोख विसक्षण वीक्षणा सुकृत क्रीडा सोडालकुतंधूराचिचि पिञ्च श्रे प्रपञ्च न चुञ्चुवः पुरविजयिन कम्पातीरे पुरन्ति मनोरथाः कलितरदय काञ्ची लीलाविधौ कविमण्डली वचनलकरी वा सन्तीनाम् वसन्त कुचलविधये भूयासुर्मे कुरंग विलोचना कुसुम विशिकारा ते अक्षण कुतूहल तो विभ्र कभलिततमस्काण्डाम् तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानाम् अरुन्धुतशेखराः नयनसरणेनेदीयांस कथानुभवन्ति मे तरुणजलक्ष्यामा फलविभ्रमाः अचरममिषोम् दीनं मीनध्वजस्य मुगश्रिया सरसि जभुवो यानं लानम् गतेन च मञ्जुना त्रिदच गिरा च विधन्वती धीरं त्रिलोचनसुन्दरी जननि भुवने शङ्करम् येखम् कियन्तमनेकसम् कुपुरुषकरभ्रष्ठे दुष्टैर्तनै उदरं भरीः तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमतिमयिते किञ्चेत् काञ्चीपुरी मणिदीपिके स्फुरत् रत्नम् स्फुरत्करुणानटी विहरणकलागेखम् काञ्चीपुरे मणिभूषणं जगति मखतो मोहव्याधे नृणाम् परमौषधम् पुरहरदृश्यां सापल्यं मे पुरपरिञ्जृम्पताम् मुनिजनमनो दाम्ने दाम्ने वचोमय जाग्न हिमगिरितटप्राक्पराय शराय परात्मने विहरणजुषे काञ्जीदेशे महेश्वरलोचन त्रतय सरसक्रीडा सौधाङ्गणाय नमो नमः मरकतरुषां प्रत्यादेशम् महेश्वर 就上。 अमृतलहरीपूरम् पारम् भवाग्यपयो निधेः सुचरितपलम् काञ्चिभाजो जनस्य पशेलिमम् हिमशिखरिणो वंशस्यैकम् वदं समुपास्महे प्रणमनदिनारम्भे कम्पानती सखीतावके सरसकवितोन्मेष पूषा सतां समुदञ्चित प्रतिभट महाप्रौढ प्रोद्यत्कविद्वकुमुद्वती नयति तरसा निद्रा नगेश्वर कन्यके समितजटिमारम्भा కంపాతటి కంపాతీ నికటశరీ నిగదదురితస్తోమా సుమనో వంచా పాంచాయుతి పరదేవత सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु दिशना पीट्या जाट्यातिरेकदं त्वया कुमुतसुषमा मैत्रीपात्रे वदंसितकुन्तलां जगति समितस्तम्भां कम्पानी निलयामसौ श्रयदिहि गलत् तन्द्रा चन्द्रावतं स सखधर्मिणी परिमलपरिभागोद्रेकम् पयोमुषिकाञ्चने शिखरिणि पुनर्द्वैती भावं सशिन्यरुणातपम् अपि च जनयन् कम्भो लक्ष्मीमहम् भुनि गोप्यसौ देशे शखास्ति पराक्रमः

सरसकविताभाजाम् काञ्चीपुरोदरसीमया तटपरिसरैनीहाराद्रे वचोभिरकृत्रिमये किमिव न तुलामन्मच्छेतो महेश्वरी गाहते नयनयुगलीमास्माकीनां कदानुफले विददधिकधौ व्याकुर्वाणा गजेन्द्रसमत्क्रियाम् मरकदरुषो महोचान मृताः सुकृतविभवा प्राञ्च काञ्चीवतं सदुरन्धराः मनसि जयस पारम्पर्यम् मरन्त मधुरललितम् सक्षूर्मनीषिमनोहरम् पुरविजयिन सर्वस्वम् तत्पुरस्कुरुते कथ शिदिधमोलीला नीलारविन्दलोचना दगनविलसत्पाला श्रीकामकोटिमुपास्महे करदृतलसच्चूलाम् कलारिषि तिहराम् परां मनसि जगृपालीलां लो लोलालकामालिके कला कविकुलवच कैरववनी सरज्जोत्स्नाधारा सशधरसि शुश्लाक्यमुकुटी पुनीतेन तट सौहार्तरला कदा चक्षुर्मार्गम् कनगिरिदानुष्कमहिषी नमस्तान्नम् रेभ्य तनकलच गुरुणा तधानेभ्य चूटाभरणम् अमृष्यन्ति शिशिरम् सदा वास्तव्येभ्य सविध भुवि कम्पाक्यसरिते यशो व्यापारेभ्य सुकृतभिभवेभ्यो रतिपथेः असूयन्ती मरकतरुचो कथम् बंशुम् भन्ति चरणनगसन्ध्रांशुपटलैः तमो मुद्राम् विद्रा वयतु मम काञ्चीनिलयन हरोत्सङ्घ श्रीमन् मणिगृहमहादीपकलिका अनाद्यन्ताकाशीत् सुजनयनानन्दजननी निरुन्दाना कान्तिम् निजरुचिविलासैर्जलमु स्मरारेस्तारल्यम् मनसि जनयन्तो स्वयमहो गलत्कम्पाशम्पा परिलसति कम्पा परिसरे सुदाडिण्ढीरश्री स्मितरुचिषु तुण्डीरविषयम् परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः తాబా గయతుమే కాంక్షితతరుం దృసా మఈ శానినాం శుక్రతపలా పాండిత్యగరిమా క్రపాదారో ద్రోనేం कृपणदिषणानाम् प्रणमता निहन्त्री सन्तापम् निगममुकुटोत्तमस्कलिका पराकाङ्क्षी लीला परिचयवती पर्वतसुता गिराम् नी देवी गिरि परतन्त्रा विजयते कवित्वश्रीकन्थ सुकृतपरिपाटी हिम गिरेः विदात्री विश्वेषाम् विषमचरवीरध्वजपटी सखीकम्पानद्या पदहसितपादोजयुगली पुराणी पायान्नाम् पुरमदनशाम्राज्यपदभीम् दरिद्राह्णा मध्ये दरदलिततापिञ्च सुषमाः स्तना भोग क्लान्ध तरुणहरिणाङ्गाकिदकशाः हरा दीना विबुध मुकुटी सुम्पतपधा कदा कम्पादीरे कथयविह गिरिसुते ರೀವರ್ತುಸ್ತೆಮ ತ್ಯಿ ಮಮ ಗಿರಾ ದೇವಿ ಮನಸೋ ನರೀ ನರ್ತೂ ಪ್ರೌಢ ವದನಕಮಲೇ ವಾಕ್ಯಲಹರೀ ಶರೀಶರ್ತು ಪ್ರಜ್ಞಾ ಜನನಿ ಜಡಿಮಾಸ್ಮತ್ಪರಿ ಜನೇ ಶರೀಶರ್ತುಸ್ವೈರ ಜನನಿ ಮಯಿ ಕಾಕ್ಷಿ ಕರುಣ क्षणाते कामाक्षी भ्रमरसुषमाशिक्षणगुरुः कडाक्षव्याक्षेपो मम भवतु मोक्षाय विपधा नरी नर्तुस्वैरम् वचनलकरी निर्झरपुरी सरिद्वीचीनीची करणपटुरास्ये मम सत पुरस्तान्मे भूय प्रशमबरस्तान् मम रुजा कम्पातट विकृति सम्पादिनि दृशोः इमां याञ्ज्ञा मूरि कुरु च पति दूरी कुरुतमः परिपाकम् मत्कम् कम, सपति भूतलोकम् च